प्रेक्षा एवं षण्णामुक्ति षण्णामुत्प्रेक्षाणां धूमस्तोमम् इत्यादि क्रमेण उदाहरणानि। रजनीमुखे सर्वत्र विसृत्वरस्य तमसः नैल्यदृष्टिप्रतिरोधकत्वादि धर्मसम्बन्धेन गम्यमानेन निमित्तेन सद्यप्रियविघटित सर्वदेशस्थित कोकाङ्गना हृदुपगत प्रज्वलिष्टद्विरहानलधूमस्तोम तादात्म्यसम्भावना स्वरूपोत्प्रेक्षा तमसः विषयस्य उपादानात् उक्तविषया विषयः अत्र तमः। तमः तत्र शब्देन दृश्यते, शब्देन उच्यते, तस्मात् विषयः यः अन्धकारः अस्ति सः उक्तः शब्ददः प्रतिपादितः। अन्यद् वाक्यं किम् अस्ति, लिम्फतीव तमोऽङ्गानि वर्षतीवाञ्जनं नभः इति वाक्यमस्ति। कश्चन जनः अन्धकारे गच्छन्नस्ति तदा सः इत्थं कल्पयति, तमः एषः अन्धकारः अङ्गानि मम देहावयवान् अथवा देहं शरीरं वा लिम्पति इव देहस्य लेपनं करोति इव वर्षति वाञ्जनं नभः। नभः अञ्जनं वर्षति इव आकाशः कज्जलम् एव वर्षति इव वर्षति इव। एतस्य विवरणं किं करोति दीक्षितः, तमोव्यापनस्य नवः प्रवृतिभूपर्यन्त सकलवस्तुसान्द्रमलिनीकरणेन निमित्तेन तमःकर्तृकलेपनतालात्मोत्प्रेक्षा नभःकर्तृक अञ्जनवर्षणतालात्मोत्प्रेक्षा अनुक्त विषया स्वरूपोत्प्रेक्षा उभयत्रापि विषयभूत तमोव्यापनस्य अनुपाना। अत्र चिन्तनीयमस्ति, अन्धकारं दृष्ट्वा धूमस्तोमः इव इति उत्प्रेक्षां कृतवान् पूर्वस्मिन् वाक्ये। तत्र वर्णनीयः अंशः अन्धकारः, दृश्यमानः अन्धकारः, अन्धकारं धूमस्तोमः इति वर्णितः। अत्र अन्धकारः अङ्गानि लिम्पति इव इत्यस्ति, अङ्गलेपनं करोति इव। तर्हि केवलम् अन्धकारः न दृष्टः कविना, किं दृष्टं तर्हि, तमसः व्यापनं, तमसः प्रसारः व्यापनं दृष्टं। सूर्यस्य कान्तिः यथा यथा दूरं दूरं गच्छति तथा तथा अन्धकारः व्याप्नोति, अन्धकारस्य व्यापनं दृष्टम्, अन्धकारस्य व्याप्तिः, सर्वप्रदेशं व्याप्यस्थितः अन्धकारः, तमसः व्यापनम् अत्र विषयः। तत्र तत् कविना दृष्टमस्ति वस्तुतः, तत् तमसः व्यापन, तमसः व्याप्ति कविना दृष्टं वस्तु भवति, तमसः व्यापनं विषयः। तमसः व्यापनं विषयः
तमसः व्यापनं यदस्ति तद् व्यापनं स्वीकृत्य कविः किं वर्णितवान्? लेपनं व्यापनं यदा आसीत् तद्दृष्ट्वा लेपनं व्यापनं श्लोके नास्ति खलु, शब्दतः न गृहीतं तत्, तस्मात् अनुक्तविषयस्वरूपोऽत्रे विषयः तमसः व्यापनं, व्यापनं श्लोके अस्ति वा? पठतु व्यापनं श्लोके, श्लोके श्लोकं पठतु। लिम्पतीव तमोऽङ्गानि वर्षति वाञ्छन्नभा। विषयः यः अस्ति सः अनुक्तः, पूर्वस्मिन् श्लोके तथा न, अन्धकार एव दृष्टः, अन्धकारम् एव धूमस्तोमः इति कल्पितवान्। तर्हि वर्णनीय अन्ध न, तत्र साक्षात् दृश्यमानं वस्तु तमः, अन्धकारः यः अस्ति स तु दृष्टः, तमेव शब्देन प्रतिपादितवान् वाक्ये। अत्र व्यापनं दृष्टं, किन्तु व्यापनं शब्दतः न प्रतिपादितं, नास्ति शब्दे, अनुक्तविषया स्वरूपोत्प्रेक्षा इति भवति। विषयः व्यापनम् एव, अन्यदुत्प्रेक्षणं कृतवान्। अञ्जनस्य वर्षणम् एतत् दृष्ट्वा एव इति उक्तवान्। उत्प्रेक्षाद्वयं कृतम्, एकमेव दृष्टम्। कवेः वर्णन चमत्कारः, तत्र अस्माभिः किमपि कर्तुं शक्यते, दश उत्प्रेक्षणानि अपि कर्तुं शक्यानि उत्प्रेक्षणानि, एका एव उत्प्रेक्षा कर्तव्या इति न, दश वा करोतु, सामर्थ्यं भवति। बाणभट्टस्य कादम्बरीग्रन्थे पञ्चविंशत्यधिकाः भवन्ति क्रमशः, वन् बै वन्, वन् बै वन् उत्प्रेक्षा, यत्किञ्चित् वर्णयेत् चेत् पञ्चविंशत्यधिकाः उत्प्रेक्षा, तस्य सामर्थ्यम्। नभः अञ्जनं वर्षति इव, नभः गरलं वमति इव, करोतु। अस्तं गच्छन् सूर्यः धूमपानं कृत्वा गतः इव, किमपि वदतु। अन्यदन्यत् भवता सामर्थ्यानुसारेण नाना उत्प्रेक्षाः भवितुमर्हति। विषयः एक एव अस्ति, उत्प्रेक्षादेव। दीक्षितः किं विवृणोति अत्र? तमो व्यापनं विषयः अस्ति, तमो व्यापनं कथं दृश्यते? नभः प्रभृति भूपर्यन्त सकलवस्तु सान्द्रमलिनीकरणम्। नभः तमः, तमः प्रभृति आकाशात् आरभ्य इत्यर्थः, भूपर्यन्त भूमिपर्यन्तं सकलवस्तु सान्द्रमलिनीकरणं करोति, सर्वाणि वस्तूनि अत्यन्तं मलिनयुक्तम् इव करोति खलु तमः, तमः व्याप्तं चेत् सर्वं ब्लाक् ब्लाक्। तन्निमित्तेन इत्यर्थः,
मलिनीकरणेन निमित्तेन, मलिनीकरणमेव अत्र निमित्तं कारणं, निमित्तेन किं कृतवान्, तमः कर्तृक लेपनतादात्मोत्प्रेक्षा, नभः कर्तृक अञ्जनवर्षणतादात्मोत्प्रेक्षा। तर्हि भवद्भिः एषा भाषा ज्ञायते खलु, रामः ग्रामं गच्छति, तत्र रामकर्तृकं रामकर्मकं गमनं, प्रयासेन्या दीक्षिता उक्ता। वस्तुतः किम् अस्ति कविना प्रथमं दृष्टं किम् अस्ति? तमःकर्तृकं सकल देश कर्मकं व्यापनं इतोपि किं भिन्नमपि भवितुमर्हति इदानीं तावत् स्वीकरोतु। एतत् कविना दृष्टं तमःकर्तृकं सकलदेशकर्मकं व्यापनम्, एतत् कविना दृष्टं। वस्तुस्थितिः एतत्, अन्यथापि वक्तुं शक्यते। दीक्षितेन उक्तं तमःकर्तृकम् आकाशप्रभृतिभूपर्यन्तकसकलवस्तुमलिनीकरणं, सकलवस्तुकर्मकं मलिनीकरणम् इति वक्तुं शक्यते। तदपि तमःकर्तृकं सकलवस्तुकर्मकं मलिनीकरणम्, एषा वस्तुस्थितिः। उत्प्रेक्षाभागः कः? तमःकर्तृकं अङ्गकर्मकं लेपनम् इव, तमःकर्तृकं अत्र वर्षधातुः अञ्जनं वर्षति न मया तमः इत्युक्ते तमः नभःकर्तृकं, नभःकर्तृकं तमःकर्तृकम् अङ्गकर्मकं लेपनम् इति, तमःकर्तृकं सकलदेशकर्मकं व्यापनमस्ति, तद् व्यापनं तमःकर्तृकम् अङ्गकर्मकं लेपनम् इव। तमःकर्तृकं सकलवस्तुकर्मकं मलिनीकरणं यदस्ति, नभःकर्तृकम् अञ्जनकर्मकं वर्षणम् इव। एवं कवेः कल्पनं दीक्षितः वर्णितः।
तमःकर्तृकम् अङ्गकर्मकम् लेपनम् इव नवःकर्तृकम् अङ्गकर्मकम् वर्षणम् इव एकवारं मनसि ऐडिया उत्पद्यते चेत् तत् स्टिक् भवति, बहु किमपि नास्ति, तत् किञ्चित् लिङ्क् लभ्यते चेत् अत्र उत्प्रेक्षाभागः अत्र अस्ति, अत्र अस्ति उत्प्रेक्षाभागः। किन्तु अत्र विषयः उक्तः नास्ति, विषयः उक्तः नास्ति। विषयः कः? भवद्भिरे उक्तं खलु इदानीं विषयः लिखितमेव अस्ति खलु, व्यापनं, तमसः व्यापनं विषयः। विषयः श्लोके शब्दतः उक्तः नास्ति। पूर्वस्मिन् श्लोके विषयः तमसः व्यापनं न, केवलम् अन्धकारः, केवलम् अन्धकारः, अन्धकारस्तु तमः इति शब्देन गृहीतः। विषयः तर्हि उक्तः जातः पूर्वोदाहरणे, अत्र तु अनुक्तः। तदेव दीक्षितैः वर्णितं, तमो व्यापनस्य नभः प्रभृति भूपर्यन्त सकलवस्तु सान्द्रमलिनीकरणेन निमित्तेन तमःकर्तृकलेपनतादात्म्योत्प्रेक्ष। तमःकर्तृक सकलदेशकर्मकं व्यापनं यदस्ति, व्यापनं तमःकर्तृक अङ्गकर्मकलेपन अभेदेन उत्प्रेक्षितम्, लेपनाभेदेन उत्प्रेक्षितम्। लेपनसादृश्येन न, लेपन अभेदेन उत्प्रेक्षितम्, तथैव साधु अभेदः तत्र उष्यमानः अस्ति चेत् उत्प्रेक्षालङ्कारः, अभेदः निश्चीयमानः अस्ति चेत् रूपकालङ्कारः। अभेदः अत्र निश्चितः नास्ति, तं पुरुषं मन्ये इति कथयति, पुरुष एव इति तु न। अभेदः अत्र सम्भाव्यमान, तस्मात् तादात्म्यस्य अभेदस्य उत्प्रेक्षा भवति। तदेव तमःकर्तृकं सकलवस्तुकर्मकं मलिनीकरणं यदस्ति, तत् कर्तारमेव चेत् कृतवान् कविः, नभः कर्तृकम् अञ्जनकर्मकं वर्षणम् इति कल्पितवान्। तर्हि तमःकर्तृकं सकलवस्तुकर्मकं मलिनीकरणं यदस्ति, तदेव नभःकर्तृकम् अञ्जनकर्मकं वर्षणम् इव। एतत् मलिनीकरणं यदस्ति तत् वर्षणाभेदेन उत्प्रेक्षितम्, मलिनीकरणं वर्षण अभेदेन उत्प्रेक्षितम्। सत्यम् साधारणधर्मः निमित्तम् इति शब्देन दीक्षितैः उक्तम्। मुखं चन्द्रं मन्ये इत्यत्र मुखे च चन्द्रे च सामान्यतया स्थितः आह्लादकत्वादिधर्मः उत्प्रेक्षायां हेतुः। मुखं चन्द्रं मन्ये इति वाक्यवस्तु, किमर्थं तथा उक्तवान् सः? मुखे च चन्द्रे च क्वामं कश्चन धर्मः अस्ति, तं धर्ममाश्रित्य मुखं चन्द्रं मन्ये। स
सामान्य धर्म एव निमित्तं भवति उत्प्रेक्षाया तथैव अत्राप्यस्ति अत्र किम् अस्ति दीक्षिते दीक्षिते एकं निमित्त शब्दः सकल देश व्यापन पुनः सकल वस्तु मलिनीकरण उभयत्र अस्ति अत्रापि अस्ति अत्रापि उभयत्र अस्ति तमः सर्वं मलिनं करोति इति वर्णयति न विषयः तथा अञ्जनमपि तथैव करोति कज्जलं कज्जलं यदस्ति तत् पतति चेत् सर्वं ब्लाक् ब्लाक् तस्मात् तमसः आकाशादारभ्य भूपर्यन्तं यत् व्यापनं दृष्टं तद् व्यापनं कज्जलं पतति इव इत्यर्थः कज्जलं पतति चेदपि तथा स्यात् इत्यर्थः कज्जलं पतति चेदपि एवमेव सर्वं ब्लाक् ब्लाक् भवति मलिनं मलिनं भवति तस्मात् तथा उक्तवान् खलु तमसः व्यापनं सर्वत्र ब्लाक् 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 करोति खलु अञ्जनमपि तथैव करोति साधारणधर्मः अस्ति एव साधारणधर्ममेव निमित्तरूपेण स्वीकृत्य एतत् एतत् इति मन्ये इति उत्प्रेक्षां करोति कविः तर्हि किं जातं लिम्पतीव तमोऽङ्गानि वर्षतीवाञ्जनं नभः इत्यत्र वाक्यस्य साक्षादर्थः भवति तमः अन्धकारः अङ्गानि लिम्पति इव लेपयति पुनः वर्षतीवाञ्जनं नभः नभः आकाश एव स्वयं कज्जलं वर्षति इव तमसः व्यापनं दृष्ट्वा इत्थं कविः उक्तः तमसः व्यापनं यदा भवति तदा अर्थः भवति देहे सर्वत्र एवम् आवृतम् इव भवति तस्मात् लिम्पति इव तमसः व्यापनं सर्वत्र जातं चेत् सर्वत्र ब्लाक् ब्लाक् दृष्टं तस्मात् आकाश एव कज्जलं वर्षति इव श्लोकस्य अर्थः स्फुटतया ज्ञायते चेत् लक्षणसमन्वये क्लेशः नास्ति तदेव उक्तं तैः उभयत्रापि विषयभूततमो व्यापनस्य अनुपादानात् अनुक्तविषयास्वरूपोत्प्रेक्षा अत्र पूर्णविरामः न देयः स्वरूपोत्प्रेक्षा पूर्णविराम उभयत्रापि विषयभूततमो व्यापनस्य अनुपादानात् हिन्दीपण्डितः वाक्यविन्यासं सम्यक् न जाय हिन्दीपण्डितः काशीपण्डितः चौखम्बा विरामः सम्भवति वा तत्र वाक्ये हेतुः वाक्यस्य खण्डः अत्र रामः वनं गच्छति पितुः आज्ञा अस्ति इति हेतोः भिन्नं वाक्यं वा संस्कृतसम्प्रदायं न जानाति भवान् सर्वग्रन्थेषु तथैव कुर्वन्ति इति हिन्दीपण्डितः संस्कृतपण्डितः इति कथयतु अर्हता नास्ति
हिन्दीपण्डित किमपि वदतु। शङ्करभाष्यग्रन्थमपि तथा प्रिण्ट् कुर्वन्ति, महान् क्लेशः अभवत्, अर्थः एव उल्टा अभवत्, वर्गे द्विवारं त्रिवारं तथा जातं। शङ्करभाष्यपाठकाले वाक्यखण्डः भिन्नः भवति, भिन्नः अर्थः भवति, उल्टा अर्थः। हिन्दीपण्डितानां दोषः अस्ति, बहुषु ग्रन्थेषु अस्ति, दर्पणग्रन्थेपि अस्ति। एवं पश्यामः चौखण्ड, इदानीं केचन तत्र उत्थाय पृष्टवन्तः, भवता दीक्षितमहोदयेन यत् व्याख्यातमस्ति तत् असत्, नाङ्गीकुर्मः। तमःकर्तृकं सकलदेशकर्मकं व्यापनं, तत् तमःकर्तृकम् अङ्गकर्मकं लेपनम् इव उत्प्रेक्षा भवति इति भवद्भिः यदुक्तं तन्न स्वीक्रियते। ते वर्णयन्ति नन्नु अत्र तमसः व्यापनेन निमित्तेन लेपनकर्तृतारात्म्योत्प्रेक्षा, नभसः भूपर्यन्तं गाढनीलिमव्याप्तत्वेन निमित्तेन अञ्जनवर्षणकर्तृतारात्म्योत्प्रेक्षा चेति उत्प्रेक्षाद्वयम् उक्तविषयमेव अस्तु। दीक्षितेन उक्तं विषयः अत्र उक्तः नास्ति, विषयः अत्र उक्तः अस्ति। विषयः कः? विषयः तमः तेषां पक्षे सामान्या न सन्ति ते। सकलदेश व्यापनाश्रयं तमः, ग्रन्थे तथैव व्यापनकर्तृतम ईदृशं तमः अङ्गकर्मक लेपनकर्तृ इव इदानीं किं जातं? विषयः अन्धकारः इति जातम्, अन्धकारस्य व्यापनम् इति न जातम्। तथैव खलु सम्भूतमिदानीं? किमर्थमेवं? ये वैयाकरणाः सन्ति ते उक्तवन्तः एतद् भवद्भिरपि ज्ञायते, शाब्दबोधे क्रिया एव प्रधाना भवति इति वैयाकरणाः उक्तवन्तः। तस्मात् रामो ग्रामं गच्छति इत्यादिषु रामकर्तृकं ग्रामकर्मकं गमनम् अन्ते विधेयत्वेन, किन्तु नैयायिकाः इतः विप्रतिपन्ना तथा नाङ्गीकुर्मः। तैः किमुक्तं? ग्रामकर्मक गमनानुकूलकृतिमान् रामः, अथवा एतत् शैल्या कथयामश्चेत् ग्रामकर्मक गमनकर्ता रामः। तार्किकैः उक्तं सम्यक् वा? रामः कुत्र गच्छति? कर्तृप्रधानतया क्रियाप्रधानतया वैयाकरणा उक्तवान्। दीक्षितेन किं कृतं?
तमः कर्तृकं सकल देशकर्मकं व्यापनं क्रियाप्रधानतया व्यापनं श्लोकेन उक्तं तस्मात् किं जातं विषयः श्लोकेन उक्तः अनुक्त विषया स्वरूपोत्प्रेक्षा इति वर्णनं कृतम्। न्यायिका दीक्षितस्य गोष्ठ्यां कृता पृष्ठभागे स्थिता अत्यन्तं पृष्ठभागः तां नास्ति टैम् अस्ति फ्री अस्ति इति कारणम् आगत्य स्थिता तदा दीक्षिता किं कृत इतः पूर्वं न्यायगोष्ठीं समाप्य आगतः इदानीम् अलङ्कारिकगोष्ठीम् आगत्य एवं शाब्दबोधः वक्तव्यः इति पृष्ठ कुर्वन् अलङ्कारिकगोष्ठीम् आगत्य वैयाकरणपक्षे स्थिता यतोहि साहित्यशास्त्रे वैयाकरणमार्गः अस्ति। अत्र यदि न्यायमार्गः उच्यते चेत् नेक्स्ट् गोष्ठ्याम् अध्यक्षस्थानं न लभ्यते दीक्षितस्य न भवति। एतेषां सन्तोषः यथा भवति तथैव व्याख्यानं दीक्षितः स्वयं न्यायिका अपि नास्ति अलङ्कारिका अपि नास्ति वैयाकरणापि नास्ति स्वयं मीमांसा कोऽपि सम्बन्धः नास्ति यथा अन्येषां सन्तोषः तथा व्याख्याय गच्छति। दीक्षितः वैयाकरणमार्गमाश्रित्य अलङ्कारिकाणां सन्तोषः अस्तु इति कारणात् वैयाकरणमार्गमाश्रित्य अत्र क्रियापदमुख्यविशेषकशाब्दबोधं स्वीकृतवान् तदा विषयः अनुक्तः भवति व्यापनं भवति व्यापनं न उच्यते श्लोके किन्तु न्यायिकमते तु सकलदेशकर्मकव्यापनकर्तृ तमः शाब्दबोधः तथा तमस्तु अस्ति व्यापनमनुक्तं भवतु अस्माकं तमः प्रधानं खलु कर्तृत्वेन तमः प्रधानं तमः इति शब्दे अस्ति लिम्पतीव तमोऽङ्गान् अस्ति खलु तमोऽङ्गान् कर्ता स्थितः शब्दः विषयः उक्त एव अस्ति खलु क्रियापदमुख्यविशेषकशाब्दबोधः क्रियते चेत् दीक्षितपक्षः प्रथमान्तमुख्यविशेषकशाब्दबोधः स्वीक्रियते चेत् नैयायिकपक्षः भवतां कः पक्षः साधु इति वा रामो ग्रामं गच्छति रामः वनं गतवान् यत्र रामकर्तृकं वनकर्मकं गमनं प्रतीयते वा अथवा राम वनकर्मक गमनकर्ता राम नैयायिकपक्षे किञ्चित् वेद गमनापेक्षया गमनवान् प्रतीयते इति साधु गुणं प्रतीयते गमनं गुणः क्रिया क्रिया कश्चन धर्मः द्रव्ये तिष्ठति रामः द्रव्य रामः धर्म क्रियाधर्म भवतां वोट् कुत्र भवति मोदी कृते भवति वा राहुल कृते आम आदमी को भी नास्ति वा अत्र अरविन्द केजरीवाल ते तथा चिन्तये आम आदमी पण्डितानामत्र अद्यापि निर्णयः नास्ति
क्रियापदम विशेषक शब्द बोध समीचीनो वा प्रथमांत मुख्य विशेषक शब्द बोध अर्थात कर्तृ शब्द एव प्रधान वाक्ये इति भाव अयम न्यायिक पक्ष क्रियापदम एव प्रधानम इति वैयाकरण पक्ष कः पक्ष साधु इति भवन तत्तद् गोष्ठीं गत्वा व्याकरण पूर्वकालतः अपि न अलंकारिका पूर्वकालतः अपि व्याकरण मार्गम अनुसर दंडी भामह इतः आरभ्य बहु प्राक्तन सार्धसहस्र वर्षेभ्यः पूर्व अपि तथैव आसीत् दंडी अपि तथैव आनंदवर्धन अभिनव गुप्ता मम्मट अपय दीक्षित सर्वे आनंदवर्धना तथा उत्तवा प्रथम विद्वांसो वैयाकरण आनंदवर्धन से वाक्यं तत् व्याकरण मार्ग आश्रय केवल जगन्नाथ पंडित न्यायपक्ष आश्रय मेजॉरिटी नास्ति इसमें मेजॉरिटी नास्ति चेत् स्थानं न लभ्यते किंतु न्यायपक्षे स्थितः अस्ति जगन्नाथ दीक्षितस्य एतत् सर्वं खण्डये तदेव उक्तं ननु अत्र तमसः व्यापनेन निमित्तेन लेपनकर्तृतादात्मोत्प्रेक्षा नभसः भूपर्यन्तं गाढनीलिमव्याप्तत्वेन निमित्तेन अञ्जनवर्षणकर्तृतादात्मोत्प्रेक्षा कर्तृशब्दः स्वीक्रियते सकलदेशनव्यापनकर्तृतमः तादृशं तमः अङ्गकर्मकलेपनकर्तृतादात्म्येन तदा किं भवति तमः विषयः इति भवति तो हि वाक्यस्य अन्ते तमः एव अस्ति विषयः तमः इति शब्दस्य श्लोके अस्ति लिम्पति वतमोङ्गान् विषयः उक्त एव जातः दीक्षित जी क्या बोल रहे हैं आप दीक्षित हिंदी सम्यक् न जाने तमिलनाडु प्रदेश क्योंकि क्यों भी वदती दीक्षित ही उक्तम दीक्षित ने ज्ञातम तथा कर्तृ कर्तृ इत्यादि का उक्तम तथा ज्ञातम एवमेव आक्षेपम नस्ति मैवम एवम न भवति लिम्पति वर्षति इति आख्यातयोः कर्तृवाचकत्वे अपि भावप्रधानम् आख्यातम् इति स्मृते धात्वर्थक्रियायाः एव प्राधान्येन तदुपसर्जनत्वेन अन्वितस्य कर्तुः उत्प्रेक्षणीयतया अन्यत्र अन्वयासंभवात् एवं वक्तुं न शक्यते मा एवं यतो हि लिम्पति वर्षति इति प्रयोगः अस्ति अत्र तिप्रत्ययः कं प्रतिपादयति कर्तारं प्रतिपादयति तिप्रत्ययस्य अर्थः तथैव खलु करोति गच्छति कर्तारं वदति तत्र आख्यातप्रत्ययः यः अस्ति आख्यातप्रत्ययः कर्तारं वदति व्याकरणशास्त्रे तथैव उच्यते तत्र वैयाकरणानाम् इत्थमेव आक्षिपन्ति नैयायिका बौद्धिरेव उच्यते आख्यातप्रत्ययः कर्तारं प्रतिपादयति किन्तु गच्छति इत्यत्र कर्ता न भाति गमनक्रिया भाति किमेतत् क्रियावान् कर्ता भाति चेत् अङ्गीक्रियते एतत् तथा नास्ति कर्तृति क्रिया भाति समीचीनं न
किमपि भवता भवद्भिः किमपि एक्स्ट्रा भ्रम तत्र स्थापितः यदा चक्षुषा चक्षुः एवमस्ति सम्यक् भवति नार्मल् भवति एक्स्ट्रा एवं क्रियते चेत् दण्डदीपद्वयं दृश्यते वैयाकरणाः तथा कृतवन्तः इति तार्किकाणाम् आक्षेपः अस्ति भवतां शास्त्रे एव किमुक्तवान् आख्यातप्रत्ययस्य अर्थः कर्ता दीक्षितेन उक्तं सत्यं तथा अस्ति अस्माकं शास्त्रे वैयाकरणानां मते तथैव अस्ति लिम्पति वर्षति इत्यत्र आख्यातप्रत्ययौ स्तः तयोः कर्तृवाचकत्वम् अस्ति कर्तृवाचकत्वे अपि भावप्रधानमाख्यातम् इति स्मृतिः आख्यातं कर्तारं प्रतिपादयति इति व्यवहारे दृश्यते वाक्यप्रयोगे व्यवहारे तथा दृश्यते चेदपि स्मृतिः अस्ति स्मृतिर्नाम अत्र निरुक्तशास्त्रम् यास्कमुनिना प्रतिपादितं निरुक्तशास्त्रं निरुक्तशास्त्रस्य प्रथमभागे एव अस्ति भावप्रधानमाख्यातम् आख्यातं यद्भवति तद् आख्यातं भावप्रधानं भावः क्रिया आख्यातप्रत्ययस्य अर्थः क्रियाप्रधानतया वक्तव्यः भावप्रधानमाख्यातं विशिष्यतैः ज्ञापितमस्ति एवं दृश्यते चेत् तैः तथा ज्ञापितम् व्याकरणशास्त्रेपि तथैव अस्ति खलु एवं सम्भवति किन्तु अन्यत् मुनिः सूत्रेण उक्तवान् इति कारणात् तथा न क्रियते एवमस्ति खलु विशेषः कश्चन नियमः तत्र उच्यते तदा तदङ्गीकरणीयं भवति सामान्यं तदा अत्याज्यं भवति तथैव अत्र भावप्रधानमाख्यातमिति यास्कमुनिना निरुक्तशास्त्रे उक्तम् भावशब्दस्य तत्र क्रिया इत्यर्थः व्याकरणशास्त्रे भावशब्दस्य क्रिया इत्यपि अर्थः भावप्रधानम् आख्यातम् आख्यातप्रत्ययस्य अर्थः भावप्रधानतया वक्तव्यः इति तस्य तात्पर्यं फलति इति स्मृतेः इत्थं स्मृतिः अस्ति इति कारणात् धात्वर्थक्रियायाः एव प्राधान्येन तदुपसर्जनत्वेन अन्वितस्य कर्तुः उत्प्रेक्षणीयतया धात्वर्थस्य क्रियायाः एव प्राधान्यं भवति इति कारणेन स्मृतिबलात् किं जातं धातोः अर्थभूता क्रिया एव इति जातम् तेन कारणेन तदुपसर्जनत्वेन अन्वितस्य कर्तुः उत्प्रेक्षणीयतया अन्यत्रान्वया सम्भवात् तदुपसर्जनत्वेन अन्वितः कर्ता क्रियायाः अपि अप्रधानतया अन्वितः कर्ता वाक्ये रामः ग्रामं गच्छति इत्यत्र रामकर्तृकं ग्रामकर्मकं गमनम् इति वक्तव्यं स्मृतिबलात् तदा किं जातं रामः क्रियायाम् अप्रधानो जातः तदुपसर्जनो रामः क्रियया अप्रधानो जातः रामः वाक्यस्य विधेयभागः यः अस्ति अन्ते तस्मिन् भागे गमनं दृश्यते रामकर्तृकं ग्रामकर्मकं गमनं गमनम् अन्ते दृश्यते विधेयः तत्प्रधान तत्र रामकर्तृकं तत्र गमनमेव प्रधानतया स्थितं कर्ता तत्र तत्र बेग् मध्ये अन्तर्हितः कर्ता न प्रधान अप्रधानतया अन्वयं प्राप्नोति कर्ता वाक्ये तत्कारणात्
तदुपसर्जनत्वेन अन्वितस्य कर्तुः उत्प्रेक्षणीयतया अन्यत्र अन्वया संभवात् तादृशस्य कर्तुः उत्प्रेक्षणीयत्वं न संभवति रामकर्तृकं ग्रामकर्मकं गमनम् इत्यस्ति रामकर्तृकं गमनम् इत्येव इदानीं योशब्दः अस्ति उत्प्रेक्षावाचकः उत्प्रेक्षावाचकः अस्माभिः कुत्रचित् कल्पनीयं तस्य अन्वयः वक्तव्यः वक्तव्यं चेत् कुत्र वक्तव्यं स्यात् इदानीम् अत्र राम इत्यस्ति अत्र अन्वयस्तु न भवति समासस्य एकदेशे अन्यशब्दस्य अन्वयः न भवति रामकर्तृकं रामशब्देन साकम् इव शब्दः न अन्वेति अन्वयः वक्तव्यश्चेत् गमनम् इत्यनेन प्राधान्यात् वाक्ये अन्यत्रान्वय असम्भवात् इतः विना अन्यत्र न अन्वय तर्हि भवन्तः क्रियापदप्रयोगे रामः ग्रामं गच्छति इत्यत्र कर्ता एव प्रधानतया लभ्यते इति जानन्ति सत्यं व्याकरणा जानन्ति कर्ता एव प्रधानतया अनुभूयते वाक्ये इति स्पष्टतया जानन्ति जानन्तः अपि क्रिया एव प्रधाना भवति इति कथयन्ति स्मृतिवशा स्मृतिबलं तथा दीक्षितेन अन्यत् कारणं न उक्तम् इति स्मृतेः मुनिः उक्तवान् यः कश्चन पण्डितः उक्तवान् चेत् युक्त्या सः पाठयितुं शक्यते मुनिः उक्तवान् चेत् युक्त्या पाठनं न कर्तव्यं मुनिना यदुक्तं तदेव कथञ्चित् युक्त्या पोषणीयं भवति सर्वं खलु इदं ब्रह्म इत्युक्तं ब्रह्म न दृश्यते न वेदे उक्तमिति कारणात् सर्वं खलु इदं ब्रह्म इति अर्थः कथञ्चित् साधनीय एव न तिरस्करणे कश्चन सामान्यः जनः यत्किमपि उक्तवान् चेत् तत् युक्त्या पाठयितुमपि शक्यं महर्षिवाक्यं वेदवाक्यं तथा न भवति युक्त्या तस्य पातनम् अनुचितम् तस्मात् कथञ्चित् पोषणमेव कर्तव्यम् इति धिया वैयाकरणादिकं कृतवन्तः क्रियाप्रधानतया शाब्दबोधबोधं स्वीकृतवान् कर्तृप्रधानता वाक्ये किञ्चित् अनुभूयते चेदपि शास्त्रस्मृतिबलात् एव अङ्गीकारः तदेव कारणमुक्तं दीक्षितेन भावप्रधानम् आख्यातम् इति स्मृतेः क्रियायाः एव प्राधान्यम् तेन कारणेन तदुपसर्जनत्वेन क्रियया अप्रधानत्वेन अन्वितः कर्ता अप्रधानतया अन्वितो भवति सत्यम् तस्मात् जीवशब्दस्य अन्वयः कर्तव्यः चेत् समासस्य मध्ये अन्वयः न भवति समासस्य मध्ये न अन्वयः कानिचन वाक्यानि सन्ति एकं वा द्वयं वा त्रयं वा स्यात् अस्ति खलु देवदत्तस्य देवदत्तस्य गुरुकुलं तथा किमपि वाक्यमस्ति समासस्य मध्ये अन्वयः न भवति
यदि तार्किकाः अङ्गीकृतवन्तः वाक्यान्ते भवति कर्ता अत्र तु अन्वयः शक्यते इव शब्दस्य सकलदेशव्यापनकर्तृ क्रमः सकलकर्मकलेपनकर्तृ इव इव शब्दस्य अत्रैव अन्वयः भवति विधेयत्वात् वा किन्तु तादृशशाब्दबोधः कर्तुम् अयुक्तः इति स्मृतिबलात् ज्ञायते तस्मात् दीक्षितैः इत्थं विवरणं कृतं तर्हि किं जातं दीक्षितपक्ष एव उत्कृष्टो जातः तस्मात् विषयः व्यापनम् इत्येव भवति व्यापनं श्लोके अनुक्तं विषयः व्यापनम् इत्येव भवति व्यापनकर्तृतमः इति न भवति कर्तृप्रधानतया स्वीकारः न युज्यते भावप्रधानमाख्यातमिति यास्कस्कृते अतएव आख्यातस्य कर्तुः क्रियोपसर्जनत्वेन अन्यत्रान्वया संभवादेव अस्य उपमायाम् उपमानतया अन्वयोऽपि दण्डिना निराकृतः एतद् डेञ्जर् अस्ति भवतु आख्यातार्थः कर्ता सः क्रियोपसर्जनो भवति क्रियया अप्रधानो भवति उपसर्जनं नाम अप्रधान अप्रधानः भवति तस्मात् सः इव शब्देन अन्वयं न प्राप्यते उपमालङ्कारेऽपि एषा एव स्थितिः तस्याः मुखं चन्द्र इव भाति इत्यादिषु अपि उपमानभूतचन्द्रः यः अस्ति तेन साकम् इव शब्दस्य नान्वयः मुखं चन्द्र इव भाति वाक्यमस्ति सामान्यतः दृश्यते इव शब्दः कर्त्रा चन्द्रेण साकम् अन्वयति न भवति इति दण्डी उक्तवान् सः सप्तमशतके आसीत् दण्डी दण्डी उक्तवान् क्रियाप्रधानतया शाब्दबोधः वक्तव्यश्चेत् किं भवति मुखकर्तृकं भाणं चन्द्रकर्तृकं भाणम् इव किं जातमिदानीं चन्द्रेण साकम् अनन्वयः इव शब्दस्य अन्वयः चन्द्रेण साकं नास्ति भाणम् एतत् भाणम् एतत् भाणम् इति अत्र अत्र परिशीलयामश्चेत् पूर्णतया उल्टा तदेव उक्तं दण्डिना निराकृता कर्ता यद्युपमानं स्यात् न्यग्भूतोऽसौ क्रियापदे स्वक्रियासाधनं व्यग्रो नालमन्यद्विवेक्षितुम् दण्डिना कारिका उद्धृता कर्ता यद्युपमानं स्यात् उपमानं कर्ता केवलं चन्द्रः यदि स्यात् चन्द्रकर्तृकभाणं चेदङ्गीक्रिय दण्डिनः पक्षे चन्द्रकर्तृकभाणम् उपमानम् नैयायिकानां पक्षे केवलं चन्द्रकर्तृ
चंद्रः उपमानं भवद्भिः केवलं चंद्रः उपमानम् इति उच्यते चेत् क्रियया अयम् अप्रधानीकृतः सः स्वक्रिया साधनं व्यग्रः उपमानस्य का क्रिया अस्ति तुलनं क्रिया खलु तुलनं क्रिया साधने सः व्यग्रो भवति असमर्थो भवति अप्राधान्य नालम् अन्यत् व्यपेक्षितुं सः अन्यत् कार्यं कर्तुम् असमर्थः भवति न अलम् असमर्थः एवं दण्डिना उक्तम् एतेन कारणेन उक्तं किं कारणं क्रियाप्रधानतया शब्दबोधः वक्तव्यः एवं दृष्टिः तैः अपि कृता इत्यर्थः मया एव कृतमिति न स्मृतिफलात् मया एवं योजितमत्र इति न प्राचीनपरम्परा एव तथा अस्ति साहित्यशास्त्रे उपमालङ्कारस्थले अपि चन्द्रकर्तृकं भानम् उपमा मुखकर्तृकं भानम् उपमेयम् इव शब्दस्य अन्वये क्रियमाणे चन्द्रेण साकम् अन्वया चन्द्रकर्तृकभानं यदस्ति तेन साकम् दीक्षितः किमर्थम् एतत् कोट् कृतवान् तत् साहित्यशास्त्रे वैयाकरणपक्ष एव आश्रियते मया एव प्रथमतया आश्रियते इति मा गृह्णन्तु दीक्षितः केवलं वैयाकरणपक्षपातबुद्ध्या साहित्यशास्त्रे अपि वैयाकरणपक्षमेव स्वीकृतवान् इति आक्षेपः कर्तुं न शक्यः साहित्यशास्त्रसम्प्रदाये वैयाकरणपक्ष एव पूर्वकालतः अपि आदृतः अस्ति अन्यस्मिन् अलङ्कारे दण्डिनापि इत्थमेव निर्णयः स्वीकृतः कर्ता यद्युपमानं स्यात् सः क्रियापदे निर्भूतः क्रियापदे निर्भूतः नाम तिरस्कृतः तिरस्कृतः नाम अप्रधानो जातः निर्भूतः नाम अप्रधानो जातः तिरस्कृतः निःकारो चयमेवमेव निःकारो नाम तिरस्कारः निर्भूतः तिरस्कृतः अयं स्वक्रिया साधनं व्यग्रः तदा चन्द्रः किं भवति तुलनक्रियासाधनं व्यग्रो भवति इव इति शब्दस्य अन्वयः न लभ्यते इति कारणात् इव इति शब्दान्वयः लभ्यते चेत् तुलनक्रियां कर्तुं पारयति इव इति शब्दान्वये एव तस्य न लभ्यते इति कारणात् सः स्वक्रिया स्वतुलनक्रियाया अस्ति क्रियासाधने व्यग्रो असमर्थो तद् एवं वा एवं वा एवं वा इति कन्फ्यूषन् भवति तेन नालम् अन्यत् अपेक्षितुम् अपेक्षितुं नाम किम् अन्यदत्र कल्पयितुं नयुक्तम् इति वदति